ओम ब्रह्ममूर्धने ओम ब्रह्मांड कुंभाय ओम सुदये ओम जगज्जनमलय मेघनिमेषाय ओम अग्निर्गावोदशे गिरित्रयगद्राय तुलसीदलानि समर्पयामि अहिर्निम भोगैः प्रदेति बाहुञ्जाया हेद्रिं परिबाधमानः हस्तनो विश्वां वायुना निर्विद्वां पुमान् भूषं परिपादु विश्वतः सिन्धोरिव प्राग्भरेषु घनासो वादप्रमेयः प्रतरन्ति जिह्वाः वेदस्य दाना अनुको नद्वादि काष्ठाभिन्नन्तो विभिः पिन्वमानः कृष्णेशाभ्यां नमः नमेनः प्रजन्यो वरेखादु फलवत्यो न ओखादयः पच्यन्तां जोगतां कृष्णेशाभ्यां नमः सुगन्धद्रव्यम् अनुलेपयामि।